महिन्मस्तोत्रम् पुष्पदन्त उवाच महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदपसन्नास्त्वयि गिरः अथा वाचः सर्वः समतिपरिणामावदीर्णन् ममापेशस्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचा परममृतं निर्मितवतः तव ब्रह्मं किं वा गपिसुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तत् जगदुदयरक्षा प्रलयकृत् त्रैवस्तुव्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः किमिह किङ्काय सकलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्ये त्वयि यनवसरदुस्थो हतधियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरणादृत्य भवति अनीशो वा कुर्यात् भुवनजननेकः परिकरः यतो मन्दोस्त्वां प्रत्यमरवरसंशयरतैमे त्रयीसाङ्ख्यं योगा पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्या दृजुकुटिलनानापतजुषां नृणामेको गम्यस्त्वमसि पयसामर्णवैव मोहोक्षखट्वाङ्गं परशुरजनं भस्मफनिनः कपालं चेतीयत् तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति तु भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्तद्ध्रुवमिदं परो द्रव्याद्रव्ये जगति गतदिव्यस्तविषये समस्तेऽपेतस्मिन् पुरमतनतैर्विस्मितैव स्तुवञ्जिरेमि त्वां न खलु ननु दृष्टा मुखरता तवैश्वर्यं यत्नात् यदुपरि विरिञ्चिर्हरिरथः परिच्छेतुं याता वनलमनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगुणभ्यां गिरहयत स्वयं तस्ते ताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहु न भृतरनकण्डूपरवशां शिरःपद्मश्रेणी रचितचरणाम्बोरुहबलेः स्थिरायास्त्वद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदम् अमुष्यत्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलितां गुष्टशिरसि
प्रतिष्ठा तय्यासीत् ध्रुवमुपचितो मुख्यति कलः यदृद्धिं सूत्राम्नो वरद परमोच्चैरपि सती अधश्चक्रे बाण परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि तच्चरणयोः न अस्या उन्नत्यै भवति शिरसत्तय्यनवनतिः अकाण्डब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद यस्त्रिनयन विषं संवृतवतः सकल्माषकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति ज इनो यस्य विशिखोः स पश्यन्नीशत्वा मितरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मा न हि व शिशुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यत् भुजपरिगरुग्नग्रहगणं मुहुर्द्यौद्यौस्थ्यन्यात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभूता व्यद्व्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्य पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमिति अनेनैवोनेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथः रथाङ्गे चन्द्रार्कौ रथचरणपानिश्चरैति यदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयै क्रीडन्त्यो न खलु परतन्त्रप्रभुधियः हरिस्ते सहस्रं कमलबलिमाधाय पदयोः यदेकोने तस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेका परिणतिमसौ चक्रवपुषः त्रयाणां रक्षायै त्रिपुरहरजागरति जगतां क्रतौ सुप्ते जाग्रत् तमसि फलयोगे कृतमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसुजनः क्रियादक्षो दक्षा क्रतुपतिरधीशस्तनुभृतां ऋषीणां मार्त्विज्यं शरणदसदस्यासुरगणाः क्रतुभ्रंशस्तत्त्वः क्रतुफलविधानप्यवसिनः ध्रुवं कर्तुश्रद्धा विधुरमभिचाराहिमखाः प्रजानाथं नाथ प्रसवमभिकं स्वां दुहितरं गतं रोहीद्भूतां रिरमयिषुमृष्यस्य वपुषा धनुष्पानेर्यातं दिवमपि सपत्राकृतममं त्रिसन्तन्तेद्यापि त्यजति न मृगव्याधरवसः स्वलावण्याशंसा धृतधनुषमह्नाय तृणव पुरपृष्ठं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना अवैति त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचा सहचराः चिताभस्मालेप
स्रगपि न करोति परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनप्रत्यक्चित्ते सवितमवधायात्तमरुतः प्रहृष्यद्रोमाण प्रमदसलिलोत्सङ्गितदृशः यदा लोकाह्लादं हृदय इव निमज्जामृतमये तदत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोम त्वमसि पवनस्त्वं हुतवहः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणतां बिभ्रतुरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्ति स्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैवर्णै स्थिभिरभिरदत्तीर्णविकृति तुरीयं ते धाम ध्वनिभिरव वृन्दानमनुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्र पशुपतिरथोऽग्रः महान् तथा भीमेशाना विधियधविधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मे धाम्ने प्रणहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदभिष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वौद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमो लङ्घिनी शश्वरुद्धिः इति चकितमवन्दीकृत्य मां भक्तिराधा वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः ग्रथितगुणमहिन्मो निर्गुणस्येश्वरस्य सकलगणवरिष्ठपुष्पदन्ताभिधानो रुचिरमलघुवृत्तैस्तोत्रमेतच्चकार अहरहरनमद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तपमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रच्युतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिन्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिक्रियाः महिन्मस्तव पाठस्य कलां नार्हन्ति षोडशी कुसुमदशननामा सर्वगन्धर्वराजः शिशिशशिधरमूलैर्देवदेवस्य दासः स खलु निजमहिन्मो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीद्दिव्यदिव्यं महिन्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यप्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतं
असमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी सर्वमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदा शिवः। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः।